संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने कई विशिष्ट क्रियापदों के त्वा प्रत्ययांत रूपों का अभ्यास किया। इस पाठ के आरंभ में एक बार फिर हम उनका अभ्यास करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतनपाठे भवन्तः त्वा प्रत्ययान्तस्य किञ्चित् रूपं ज्ञातवन्तः। इदानीं वयं तस्य किञ्चित् पुनरभ्यासं कुर्मः। अहम् एकं वाक्यं वदामि, अनन्तरं भवन्तः एकैकं वाक्यं वदन्तु। अहं जलं पीत्वा पाठं पठामि। भवन्तः एकैकं वाक्यं वदन्तु। भवान् वदतु एकम्। अहं कार्यं कृत्वा बहिः गच्छामि। समीचीनम्। अहं निद्रां कृत्वा उत्तिष्ठामि। अहं शालां गत्वा आगच्छामि। भवान् वदतु। अहं पाठं पठित्वा क्रीडामि। समीचीनम्। अहम् इदानीं वाक्यद्वयं वदामि, तयोः मेलनं कृत्वा भवन्तः एकं वाक्यं वदन्तु। छात्रः पाठं पठति, टिप्पणीं लिखति। कृषकः भूमिं खनति, सस्यं रोपयति। भूमिं खनित्वा सस्यं रोपयति। सस्यं रोपयति। उत्तमम्। कृष्णः रथं स्थापयति, अर्जुनम् उपदिशति। आरक्षकः धावति, चोरं गृह्णाति। समीचीनम्। बालिका नृत्यति, जनान् तोषयति। जननी स्नानं करोति, पाकं करोति। छात्रः अध्यापकं पश्यति, नमस्करोति। युवकः चित्रालयं गच्छति, चित्रं पश्यति। पूर्वतनपाठे वयम् उदित्वा, नर्तित्वा, उक्त्वा, पक्त्वा, रुदित्वा, दग्ध्वा, स्थित्वा, इष्ट्वा इत्यादि विशिष्टानि रूपाणि ज्ञातवन्तः। इदानीं तेषाम् उपयोगं कृत्वा वाक्यानि वदन्तु। कः वदति? आरम्भे वदतु। नृत्याध्यापिका स्वयं नर्तित्वा छात्रान् पाठयति। उत्तमम्। शिक्षकः कथाम् उदित्वा बालान् सन्तोषयति। पुनः वदतु। शिक्षकः कथाम् उदित्वा बालान् तोषयति। समीचीनम्। अहं श्लोकम् उक्त्वा सर्वान् तोषयामि। समीचीनम्। पाचकः तण्डुलं पक्त्वा अन्नं करोति। समीचीनम्। अहं रुदित्वा निद्रामि। समीचीनम्। अहं स्थित्वा गीतं गायामि। अहम् इष्ट्वा संस्कृतं पठामि। अहं विद्यालयं गत्वा पाठं पठामि। पूर्वतनपाठे वयं तुमुन् प्रत्ययान्तरूपाणि कानिचन ज्ञातवन्तः। इदानीं तस्य पुनरभ्यासं कुर्मः। अहं कानिचन वाक्यानि आरम्भे कथयामि, अनन्तरं भवन्तः एकैकं वाक्यं कथयन्तु। अहं शालां गन्तुम् इच्छामि। सः पाठं पठितुं शालां गच्छति। बालिका
टिप्पणीं लेखितुं लेखनीम् अन्विष्यति। मम पिता कार्यं कर्तुं कार्यालयं गच्छति। वदतु, भवान् वदतु। बालकः मुखं प्रक्षालयितुं स्नानगृहं गच्छति। समीचीनम्। अहं पेयं पातुम् आपणं गच्छामि। अहं कन्दुकं दातुं मित्रस्य गृहं गच्छामि। समीचीनम्। जनाः चलच्चित्रं द्रष्टुं चित्रमन्दिरं गच्छन्ति। उत्तमम्। बालकः पुस्तकं क्रेतुम् आपणं गच्छति। अहं संस्कृतसम्भाषणं ज्ञातुं शिबिरम् आगच्छामि। उत्तमम्। बसवराजमहोदयः चाकलेहं खादितुम् इच्छति। अहं क्रीडितुं क्रीडाङ्गणं गच्छामि। समीचीनम्। अहं वैद्यकीयक्षेत्रे कार्यं कर्तुम् इच्छामि। उत्तमम्। अहं ज्ञानं सम्पादयितुं ग्रन्थालयं गच्छामि। समीचीनम्। सर्वाः भजनार्थम् उपवेष्टुं मन्दिरं गच्छन्ति। उत्तमम्। अहं विषयं ज्ञातुं विद्यालयं गच्छामि। अहं मनश्शास्त्रं पठितुम् इच्छामि। समीचीनम्। सा बालं प्रेषयितुं गच्छति। समीचीनम्। अहं क्रीडितुं क्रीडाङ्गणं गच्छामि। अहम् उत्तमा गायिका भवितुम् इच्छामि। उत्तमम्। अहं पाठं पठितुं गच्छामि। वयम् इदानीं केषाञ्चित् विशिष्टरूपाणाम् अभ्यासं कुर्मः। नमति, नन्तुम्। पचति, पक्तुम्। अहं वाक्यं वदामि। भक्तः देवं नमति, देवालयं गच्छति। भक्तः देवं नन्तुं देवालयं गच्छति। माता पाकं पचति, पाकशालां गच्छति। माता पाकं पक्तुं पाकशालां गच्छति। इदानीं भवन्तः एतयोः उपयोगं कृत्वा वाक्यानि वदन्तु। वदन्तु। अहं विश्वनाथं नन्तुं काशीनगरं गच्छामि। मम अग्रजः पाकं पक्तुं सम्यक् जानाति। समीचीनम्। शिष्यः गुरुं नन्तुं गुरुकुलं गच्छति। भरतः रामं नन्तुं वनं गतवान्। समीचीनं। बहु उत्तमम्। अग्रजः पायसं पक्तुं पाकशालां गच्छति। अहं नारायणं नन्तुं वैकुण्ठं गच्छामि। अहं मातरं नन्तुं गृहं गच्छामि। अहम् अन्नं पक्तुं पाकशालां गच्छामि। गृह्णाति, ग्रहीतुं। चिनोति, चेतुम्। इदानीम् अहं वाक्यं वदामि। आरक्षकः चोरं ग्रहीतुं धावति। बालकः फलानि चेतुम् आरामं गच्छति। इदानीम् एतयोः उपयोगं कृत्वा भवन्तः वाक्यानि वदन्तु। तेण्डुल्करः कन्दुकं ग्रहीतुं बहु प्रयत्नं कृतवान्। समीचीनं। राधा लोकयानं ग्रहीतुं धावति। अहं चन्द्रं ग्रहीतुं न शक्नोमि। अहं पुष्पं चेतुम् अभिलषामि। समीचीनम्। अहं फलानि चेतुम् आपणं गच्छामि।
शिशुः धावति, माता ग्रहीतुं प्रयत्नं करोति। राहुः चन्द्रं ग्रहीतुं वाञ्छति। अहम् उत्तमपुस्तकानि चेतुं नगरकेन्द्रग्रन्थालयं गच्छामि। समीचीनं, बहु उत्तमम्। गायति, गातुं, छिनत्ति, छेत्तुम्। अहं वाक्यं वदामि। अहं सम्यक् गातुं न जानामि। कृषिकः वृक्षं छेत्तुम् अरण्यं गच्छति। एतयोः उपयोगं कृत्वा इदानीं भवन्तः वाक्यानि वदन्तु। मुकुन्दः सस्यं छेत्तुं गच्छति। समीचीनम्। अहं वनस्य वृक्षं छेत्तुं न इच्छामि। अनन्तरं शिल्पा सम्यक् गातुं जानाति। उच्चैः वद। शिल्पा सम्यक् गातुं जानाति। समीचीनं। नन्दिता सुन्दरं गीतं गातुं वाञ्छति। उत्तमम्। गर्दभः सर्वदा गातुमिच्छति। अनन्तरं गायिका गीतं गातुं सङ्गीतसभां गच्छति। संगीतसभां गच्छति। समीचीनं। वज्रेण वज्रं छेत्तुं शक्यते। वज्रेण वज्रं छेत्तुं शक्यते। उत्तमं। मम मित्रं सम्यक् गातुं शक्नोति। समीचीनम्। अहम् आम्रवृक्षं छेत्तुं न इच्छामि। समीचीनं, बहु उत्तमम्। इदानीम् अहं कानिचन क्रियापदानि वदामि। तेषां तुमुन्नन्तरूपाणि भवन्तः वदन्तु। क्रीणाति, जपति, तुष्यति, कुप्यति, कोपितुं, जिघ्रति, नयति, कर्षति, कर्षति, क्रष्टुं, स्वपिति, बध्नाति, निन्दति, उत्तिष्ठति, रोदिति, क्रन्दति। बहु समीचीनम्। इदानीं भवन्तः यस्य कस्यापि उपयोगं कृत्वा वाक्यानि वदन्तु। अहं प्रातः 5 वादने उत्थातुं प्रयत्नं करोमि। समीचीनं। राघवेन्द्रः पुराणपुण्यकथां श्रोतुम् इच्छति। समीचीनम्। अहं वस्तूनि क्रेतुम् आपणं गच्छामि। अहं पाकस्य गन्धं घ्रातुं सम्यक् शक्नोमि। अहं वस्तूनि क्रेतुम् आपणं गच्छामि। अहं पाकस्य गन्धं घ्रातुं सम्यक् शक्नोमि। चोरः चोरयितुं रात्रौ सञ्चरति। सन्यासिनः जपितुं हिमालयं गच्छन्ति। शिशुः उच्चैः क्रन्दितुं शक्नोति। शिशुः उच्चैः क्रन्दितुं शक्नोति। कृषिकः भूमिं क्रष्टुं फलं स्वीकरोति। अहम् अल्पेन आहारेण तोष्टुं न शक्नोमि। अहं पुस्तकं नेतुं विस्मृतवान्। उत्तमं, बहु समीचीनम्। अहं विना कारणेन हसितुं न इच्छामि। अहं प्रातः 5 वादने उत्थातुं प्रयत्नं करोमि। बालिकाः 8 वादने स्वपितुं न इच्छन्ति। समीचीनं। नारायणः रोदितुं न इच्छति। उत्तमम्। सा अग्रजस्य हस्ते रक्षां बन्धुं गच्छति। राधा हसितुम् अभिलषति। उत्तमम्। अहम् अन्यान् निन्दितुं न इच्छामि। अहं जलं नेतुं मातुः साहाय्यं कृतवती। अहं क्रीडितुं बहु इच्छामि। गन्तुं
पठितुम, कर्तुम आदि तुमुन प्रत्ययांत रूप हैं। इनके बारे में पूर्व पाठ में ही हमने जानकारी प्राप्त किया है। कई धातुओं का तुमुन प्रत्ययांत रूपों में थोड़ा परिवर्तन होता है, जैसे नमति, नंतुम, गृह्णाति, ग्रहीतुम, चिनोति, चेतुम, जिघ्रति, घ्रातुम। इस तरह के विशिष्ट रूपों का प्रयोग करते समय हमें सावधानी बरतनी चाहिए। जैसे भक्तः देवं नन्तुं देवालयं गच्छति। अहं विश्वनाथं नन्तुं काशीनगरं गच्छामि। आरक्षकः चोरं ग्रहीतुं धावति। तेण्डुल्करः कन्दुकं ग्रहीतुं बहु प्रयत्नं कृतवान्। राधा लोकयानं ग्रहीतुं धावति। बालकः फलानि चेतुम् आरामं गच्छति। अहं फलानि चेतुम् आपणं गच्छामि। वृक्षं छेत्तुम् अरण्यं गच्छति। मुकुन्दः सस्यं छेत्तुं गच्छति। अहं वनस्य वृक्षं छेत्तुं न इच्छामि। इदानीं वयम् एकं सुभाषितं शृणुमः। प्रथमवयसि पीतं तोयमल्पं स्मरन्तः शिरसि निहितभाराः नारिकेलानराणाम् उदकममृतकल्पं दद्युराजीवितान्तम् न हि कृतमुपकारं साधवो विस्मरन्ति। न हि कृतमुपकारं साधवो विस्मरन्ति। प्रथमवयसि पीतं तोयमल्पं स्मरन्तः शिरसि निहितभाराः नारिकेलाः नराणाम्। प्रथमवयसि पीतं तोयमल्पं स्मरन्तः शिरसि निहितभाराः नारिकेलाः नराणाम् उदकममृतकल्पं दद्युराजीवितान्तम् उदकम् अमृतकल्पं दद्युः आजीवितान्तम्। न हि कृतमुपकारं साधवो विस्मरन्ति। न हि कृतमुपकारं साधवो विस्मरन्ति। न हि कृतमुपकारं साधवो विस्मरन्ति। सुभाषितस्य अर्थः एवमस्ति। नारिकेलवृक्षः यदा लघु भवति तदा जनाः तस्य किञ्चित् जलं यच्छन्ति। तेन जलेन सः नारिकेलवृक्षः वर्धते। अनन्तरं सः नारिकेलवृक्षः पूर्ववयसि पीतं जलं स्मरन् जीवितान्तं यावत् जनेभ्यः अमृतसमानं रुचिकरं जलं यच्छति। तथैव सज्जनाः अन्यैः कृतम् उपकारं स्मरन्तः
तेषां प्रत्युपकारं कुर्वन्ति, परन्तु दुर्जनाः अन्यैः कृतम् उपकारं शीघ्रमेव विस्मरन्ति। सज्जनानां स्वभावः तथा नास्ति। आजीवनं यावत् तेषाम् उपकारं स्मरन्तः जनेभ्यः उपकारं कुर्वन्ति। एषः अस्य सुभाषितस्य अर्थः। सुभाषित का अर्थ: मानव नारियल के वृक्ष को लगाते समय उसे थोड़े जल से सींचता है। नारियल का वृक्ष मनुष्य के इस उपकार को कभी नहीं भूल पाता है। उस थोड़े से जल के लिए वही नारियल वृक्ष मनुष्य को प्रचुर मात्रा में स्वादिष्ट जल प्रदान करता है। अर्थात सज्जन पुरुष दूसरों के द्वारा किए गए उपकार को कभी नहीं भूलते। अहम् इदानीम् एकां कथां कथयामि। भवन्तः सावधानेन शृण्वन्तु। एकदा महाराजस्य युधिष्ठिरस्य आस्थानं कश्चन याचकः आगच्छति। सः आगत्य महाराजं पृच्छति, भो महाराज, मह्यं 100 नाणकानि ददातु इति। महाराजः, बन्धो श्वः आगच्छतु, श्वः भवते नाणकानि ददामि इति कथयति। याचकः अस्तु महाराज इति महाराजं नमस्कृत्य गच्छति। एतत् सर्वं पार्श्वे स्थितः भीमसेनः पश्यन् आसीत्। भीमसेनः एतत् सर्वं दृष्ट्वा एकवारं किञ्चित् हसति, हसित्वा द्वारं प्रति गच्छति। महाद्वारस्य समीपे एका विजयघण्टा आसीत्। भीमसेनः तत्र गत्वा विजयघण्टायाः वादनं करोति। तत् श्रुत्वा युधिष्ठिरः विस्मितः अभवत्, यतः यदा पाण्डवसेना विजयं प्राप्नोति अथवा राज्ये विशेषः महोत्सवः भवति तदा एव सा घण्टा वाद्यते। अतः युधिष्ठिरः विस्मितः अभवत्। युधिष्ठिरः भीमसेनम् आहूय किमर्थं घण्टावादं कृतवान् इति पृच्छति। तदा भीमसेनः वदति, अग्रज, अद्य सर्वश्रेष्ठः विजयः प्राप्तः अस्ति, यतः तादृशं विजयं एतावत् पर्यन्तं जगति यः कोऽपि न प्राप्तवान् इति भीमसेनः वदति। तदा धर्मराजः, किं भवान् विनोदं वदति वा? कः सः विजयं प्राप्तवान् इति पुनः पृच्छति। तदा भीमसेनः वदति, इदानीं भवान् तं याचकं भवता अभिलषितं श्वः दास्यामि इति उक्तवान् किल? एतेन ज्ञायते भवान् श्वः पर्यन्तं निश्चयेन जीवति इति। एषः मृत्योः उपरि दिनपर्यन्तकः सर्वश्रेष्ठः विजयः भवति इति भीमसेनः उक्तवान्। तदा युधिष्ठिरः भीमसेनस्य वचनस्य तात्पर्यं ज्ञात्वा लज्जितः भवति। तदा युधिष्ठिरः तं याचकं पुनः आहूय तस्मै नाणकानि दत्त्वा तं प्रेषयति। कथायाः अर्थः ज्ञातः वा? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे। तब तक के लिए धन्यवाद।